अरण्यकाण्डे तृतीयः सर्गः। अथोवाच पुनर्वाक्यं विराधः पूरयन् वनं। पृच्छतो मम हि भ्रूतं कौ युवां क्व गमिष्यताः। तमुवाच ततो रामो राक्षसं ज्वलिताननं पृच्छन्तं सुमहातेजा इक्ष्वाकुकुलमात्मनः। क्षत्रियौ वृत्तसम्पन्नौ विद्धिनौ वनगोचरौ त्वां तु वेधितुमिच्छावः कस्त्वं चरसि दण्डकान्। तमुवाच विराधस्तु रामं सत्यपराक्रमं हन्त वक्ष्यामि ते राजन्निबोध मम राघव। पुत्रः किल जवस्याहं माता मम सतहृदा विराट इति मामुहुः पृथिव्यां सर्वराक्षसाः। तपसा चाभिनं प्राप्ता ब्रह्मणो हि प्रसादजां शस्त्रेणावध्यता लोकेश्चेत्याभेद्य त्वमेव च। उत्सृज्य प्रमदामीनामनपेक्षौ यथा गतं त्वरमाणौ पलायेधां नवां जीवितमातदे। तं रामः प्रत्युवाचेदं कोपसंवृक्तलोचनः राक्षसं विकृताकारं विराधं पापचेतनं। क्षुद्रदिक्त्वां तु हीनार्थं मृत्युमन्वेषसे ध्रुवं रणे प्राप्स्यसि सन्तिष्ट न जीवन् विमोक्षसे। ततः सज्जं धनुः कृत्वा रामः सुनिशितान् शरान् सुशीघ्रमपि सन्धाय राक्षसं निजगानः। धनुषा गुणवता सप्तबाणान् मुमोचः रुक्मपुङ्खान् महावेगान् सुपर्णानिलतुल्यगान्। ते शरीरं विराधस्य भित्त्वा बर्हिणवाससः निपेतुः शोणितादिक्ताधरण्यां पावकोपमाः। सविद्धोऽन्यस्य वैदेहीं शूलमुद्यम्य राक्षसः अभ्यद्रवस्सु सुसंक्रुद्धस्तथा रामं सलक्ष्मणं। सविनद्य महानादं शूलं शक्रध्वजोपमं प्रगृह्याशोभत तदा व्यातानन इवान्तकः। अथ तौ भ्रातरौ दीप्तं शरवर्षं ववर्षतुः विराधे राक्षसे तस्मिन् कालान्तकयमोपमे। सप्रकस्य महारौद्रस्थित्वा जृम्भतं राक्षसः जृम्भमाणस्य ते बाणाः कायान् निष्पेतुरासुगाः। स्पर्शात्तु वरदानेन प्राणान् संवृढ्य राक्षसः विराधः शूलमुद्यम्य राघवावभ्यदावता। तश्चूलं वज्रसङ्काशं गगने ज्वलनोपमं द्वाभ्यां शराभ्यां चिश्चेदरामशस्त्रभृतां वरः। तद्रामविशिखैश्चिन्नं शूलं तस्यापतद्भुवि पपातासनिनाश्चिन्नं मेरोरिव शिलातलं। तौ खड्गौ क्षिप्रमुद्यम्य कृष्णसर्पाविवोद्यतौ तूर्णमापेततुस्तस्य तदा प्रकरतां बलात्। सवद्यमानः सुभृशं भुजाभ्यां परिगृह्यातौ अप्रकम्प्यौ नरव्याघ्रौ रौद्रः प्रस्तातुमैश्चताम्। तस्याभिप्रायमाज्ञाय रामो लक्ष्मणमब्रवीत् वकत्वयमलं तावत्पदानेन तु राक्षसः यथा चेच्छति सौमित्री तदा वकतु राक्षसः। अयमेव किनः पन्था येन याति निशाचरः। स तु स्वबलवीर्येण समुक्षिप्य निशाचरः बालाविव स्कन्धगतौ चकारातिबलोत्ततः। तावारोप्य ततः स्कन्धं राघवं रजनीचरः विरातो निनदन् घोरं जगामाभिमुखो वनं। वनं महामेघनिभं प्रविष्टो
द्रुमैर्महाद्भिर्विविधैरुपेतं नानाविधैः पक्षिकुलैर्विचित्रं शिवायुतं व्यालमृगैर्विकीर्णम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये वा अरण्यकाण्डे तृतीयः सर्गः।